अनेन गणपतिमभिषिञ्चति। सवाग्मे भवते। चतुर्थामनश्नम् जपते। स विद्यावान् भवते। इत्यथर्वणवाक्यम्। ब्रह्माद्यावरणम् विद्यान्न बिभेति कदाचनेते। यो दोर्वाङ्गुरैर्यजते स वैश्रवणोपमो भवते। यो लाजैर्यजते स यशोवान् भवते। स मेधावान् भवते। यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजते स सर्वम् लभते स सर्वम् लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वे भवते। सूर्यग्रहे महानद्याम् प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवते। महाविघ्नात् प्रमुच्यते। महादोषात् प्रमुच्यते। महापापात् प्रमुच्यते। महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः।